नमश्चण्डिकायै अथ नवारणविधिः विनियोगः श्रीगणपतिर्जयती अस्य श्रीनवारणमन्त्रस्य ब्रह्मविष्णोरुद्रारिषयः गायत्रीष्गरुष्टुभश्चन्तांसि श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः ऐं बीजं ह्रीं शक्तिः क्लीं कीलकं श्रीमहाकालीमहालक्ष्मी महासरस्वतीप्रीत्यर्थे जपे न्यासे च विनियोगः ऋष्यादिन्यासः ब्रह्मविष्णोरुद्र नमः शिरसि गायत्र्युष्णिगनुष्टुच्छन्दोभ्यो नमः मुखे महाकाली महालक्ष्मी महा देवताभ्यो नमः हृदि ऐं बीजाय नमः ह्रीं शक्तये नमः पादयोः क्लीं कीलकाय नमः नाभौ ऐं ह्रीं क्लीं विच्चे, हस्तौ प्रक्षालनम् करन्यासः ॐ ऐं अङ्गुष्ठाभ्यां नमः ॐ ह्रीम तर्जनी भ्याम नमः ओम क्लीम मध्यमा भ्याम नमः ओम चामडा येि अनामिका भ्याम नमः ओम विचे कनिष्ठिका भ्याम नमः ओम आइम ह्रीम क्लीम चामडा येि करतलकरपृष्ठाभ्यां नमः हृदयादिन्यासः ऐं हृदयाय नमः ॐ ह्रीं शिरसे स्वाहा ॐ क्लीं शिखायै वषट चामुण्डायै कवचाय हुम् नेत्रत्रयाय वंषट् ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे अस्त्राय फट अक्षरन्यासः ॐ ऐं नमः शिखायाम् ॐ ह्रीं नमः दक्षिणनेत्रे ॐ क्लीं नमः वामनेत्रे ं नमः दक्षिणकर्णे ॐ मुं नमः वामकर्णे ॐ डां नमः दक्षिणनासापुटे ॐ यैं नमः वामनासापुटे ॐ विं नमः मुखे ॐ चें नमः भुजे विन्यस्याष्टवारं मूलेन व्यापकं कुर्यात् अथ दिन्यासः ऐं प्राच्यै नमः ॐ ऐं आग्नेयै नमः ॐ ह्रीं दक्षिणायै नमः ॐ ह्रीं नैऋत्यै नमः ॐ क्लीं प्रतीच्यै नमः ॐ क्लीं वायव्यै नमः ॐ चामुण्डायै उदीच्यै नमः ॐ चामुण्डायै ऐशान्यै नमः ॐ ऐं ह्रीं क्लीं चामुण्डायै विच्चे विच्चे भूम्यै नमः अथ ध्यानम् ॐ खड्गं चक्रगदेषु चापपरिघान् चूलं भुषुण्डिं शिरः शङ्खं सन्ददतीं करैस्तृनयनां सर्वाङ्गभूषावृता नीला ुतिमास्यपादशिकां सेवे महाकालिकां यामस्तौ स्वपिते हरौ कमलजो हन्तुं मधुं कैटभम् कुलिशं पद्मं धनुष्कुण्डिकां दण्डं शक्तिमसिं च चर्म जलजम् घण्टां सुराभाजनं शूलं पाशु सुदर्शने च दधति हस्तैः प्रसन्नाननां सेवेशैरिभमर्दिनीमिह लक्ष्मीं सरोजस्थितां घण्टाशूलहलानि शङ्खमुसले चक्रं धनुः सायकं। हस्ताब्जैर्दधतीं घनान्दविलसात् शीतांशु तुल्यप्रभा गौरी देहसमुद्भवान्ति माधारभूता महा पूर्वामत्र सरस्वती मनुभजे शुम्भादिनैत्यार्दिनी तदुपरान् अक्षमालिकायै अच्छा नमः इस मंत्र से माला की पूजा करके प्रार्थना करें मां माले महामाये सर्वशक्ति स्वूपिणी चतुर्वर्गस्वी सिद्धिदा भव ॐ अभिघ्नम् कुरुमाले त्वं गृह्णामि दक्षिणे करे जपकाले च सिद्ध्यर्थं प्रसीद मम सिद्धये ॐ अक्षमालाधिपतये सुसिद्धिं देहि देहि सर्वमन्त्रार्थसाधिनी साधय साधय परिकल्पय परिकल्पय स्वाहा परिकल इसके बाद ओ ऐं ह्रीम क्लीम चामुंडायै विच्चे इस नवारण मंत्र का 108 बार जप करें जप के उपरांत माला की प्रार्थना करें गुहियाति गुहियगोत्री त्वं गृहाणास्मत्कृतं जपं सिद्धिर्भवतु मे देवी त्वत्प्रसादान्महेश्वरी अथ सप्तशती न्यासः विनियोगः ॐ प्रथममध्यमोत्तरचरित्राणाम् ब्रह्मविष्णो रुद्रार्षयः श्रीमहाकाली महालक्ष्मी महासरस्वत्यो देवताः गायत्रीषुनिगनुष्टुभश्चन्दांसि नन्दाशाकम्भरी भीमाः शक्तयः रक्तदन्तिका भ्रामर्यो बीजानी अग्निवायुसूर्यास्तत्वानि ऋगयुः सामवेदाध्यानानि सकलकामनासिद्धये श्रीमहाकाली महालक्ष्मी महासरस्वती देवता प्रीत्यर्थे जपे न्यासे च विनियोगः खड्गिनी शूलिनी घोरा गदिनी चक्रिणी तथा शङ्खिनी चापिणी बाण भुषुण्डी परिघायुधा अङ्गुष्ठाभ्यां नमः ॐ शूलेन नो देव ख्गेन चाम्बिके घण्टास्वनेन नः पाहि चापज्यानिः स्वनेन च तर्जनीभ्यां नमः ॐ प्राच्यां रक्ष च च चण्डिके रक्षदक्षिणे ब्राह्मणेणात्मशूलस्य उत्तरस्यां तथेश्वरी मध्यमाभ्यां नमः सौम्यानि यानि रूपाणि त्रैलोक्ये विचरन्ति ते यानि चात्यर्थघोराणि तैरक्षास्मास्तथा भुवम् अनामिकाभ्यां नमः ॐ खड्गशूलगदादीनि यानि चास्त्राणि ते मुडिके करपल्लवसङ्गीनि तैरस्मान् रक्ष सर्वतः कनिष्ठिकाभ्यां नमः ॐ सर्वस्वरूपे सर्वेशे सर्वशक्तिसमन्विते भयेभ्यस्तराहिनो देवी दुर्गे देवी नमोऽस्तु ते करतलकरपृष्ठाभ्यां नमः तदुपरांत इन्हीं श्लोकों से हृदयादिन्यास भी करें अथ ध्यान विद्योदाम प्रभा मृगपते कंधस्थिता कन्या कलखेट विलसात धस्ता से हस्तैश्चक्रगदाशिखेटविशिखांश्चापं गुणं तर्जनीं बिभ्राणामनलात्मिकां शशिधरां दुर्गां त्रिनेत्रां भजे